वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणी। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्रीजगन्नाथो मद्गुरुः श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। वन्दे संस्कृतमातरम्। जयतु संस्कृतं जयतु भारतम्। अद्यतनस्य कार्यक्रमे प्रप्रथमतया हेमावती भगिनी प्रार्थनागीतं गायति। अतः हेमावती भगिनी। श्री गणेशा शारदा गुरुभ्यो नमः। सर्वेभ्यः नमो नमः। मम पितरं त्रिभाषा विद्वांसं वेङ्कटरामभट्टवर्यम् अहं प्रणमामि। इदं गीतं तेन रचितं। संगीतविदुषी श्रीमती जयश्री अरविन्दः भगिनी रागसंयोजनं कृतवती। तस्यै धन्यवादाः, नमस्काराश्च। संगीतज्ञानविहीनया मया गायनसमये बहुत्र दोषाः भवेयुः। ते दोषाः क्षन्तव्याः इति मम प्रार्थना। देवी भारती ते नमो नमः। ईश्वरी जगदीश्वरी पावना भवतीह बोधक नन्ददातु च शङ्करी। तावना भवतीह बोधक नन्ददातु च शङ्करी। तावकीह विभूतिरेव हि जयति जनता शुभकरी। तावकीह विभूतिरेव हि जयति जनता शुभकरी। आवकानघचरणयोर्मम विनयितां दिश शुभकरी। आवकानघचरणयोर्मम विनयितां दिश शुभकरी। देवी भारती ते नमो नमः। ईश्वरी जगदीश्वरी देवी तावकपादपङ्कज मानते नहि मोटिना। भावना सुममानसेन च नौमि भावसमाधिना। देवी तावकपादपङ्कज मानते नहि मोलिना। भावना सुममानसेन च नौमि भावसमाधिना। तावकाकृतिचारुदर्शन माचरेयमिहाधुना। तावकीमिह देहि करुणा दृष्टिमचलां सुविधिना। तावकीमिह देहि करुणा दृष्टिमचलां सुविधिना। देवी भारती ते नमो नमः। ईश्वरी जगदीश्वरी वरद वीणानादकारिणि चारुहासिनि हारिणि। द्विरदहंसमयूरगामिनि सकलविद्याकारिणि। वरद वीणानादकारिणि चारुहासिनि हारिणि। द्विरदहंसमयूरगामिनि सकलविद्याकारिणि।
हर सहोदरि वरतलोदरि कीरपुस्तकधारिणी हर सहोदरि वरतलोदरि कीरपुस्तकधारिणी स्फुरदनेकाभरणधारिणी पाहि मां शुभकारिणि स्फुरदनेकाभरणधारिणि पाहि मां शुभकारिणि देवी भारती ते नमो नमः ईश्वरी जगदीश्वरी ईश्वरी जगदीश्वरी ईश्वरी जगदीश्वरी धन्यवादाः। अद्भुतं भगिनी, अद्भुतं। सर्वेषां कृते निवेदयामि यत् हेमावती भगिनी बेङ्गलूरुनगरे निवसति। भगिनी संस्कृतभारत्याः कार्यकर्त्री अस्ति। सम्भाषणशिबिराणि भगिनी चालयति। संस्कृते भगिन्याः अत्यासक्तिः वर्तते। भगिनी अद्य सुमधुरं गीतवती। या देवी सर्वभूतेषु शक्तिरूपेण भक्तिरूपेण विद्यारूपेण संस्थिता अस्ति। नमस्तस्यै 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 नमो नमः। अधुना संस्कृतदिनम् इत्यस्मिन् विषये किञ्चित् इव अहं भाषे। अस्मात् पूर्वं मम दृश्यं किञ्चित् अहं दर्शयामि। सर्वे द्रष्टुम् अर्हन्ति इति अहं भावयामि। संस्कृतदिनं शुभमस्तु इति दृश्यते वा? दृश्यते महोदय। धन्यवादाः। अस्तु, तर्हि अग्रे सरामि। संस्कृतदिनम् अस्माकं गणस्य नाम, येन गणेन अयं कार्यक्रमः आयोज्यते, अस्माकं गणस्य नाम अस्ति दिव्यवाणी संस्कृतम् इति। अस्मिन् गणे संस्कृतस्य अनुरागिणः, संस्कृतस्य अनुयायिनः, संस्कृतस्य छात्राः च आभारतं सन्ति। केचन मैसूरुतः, केचन बेङ्गलूरुतः, केचन गोवा प्रान्ततः, केचन पुणेतः इत्येवम् अस्माकं भारतदेशस्य बहुभ्यः प्रदेशेभ्यः जनाः अस्मिन् गणे उपस्थिताः सन्ति। अत्र अस्माकम् अध्ययनम् एव मुख्योद्देशं वर्तते। तत्र 4 मार्गाः आविष्कृताः। पठनाभ्यासः, यत्र वयं सप्ताहे एकवारं वा द्विवारं वा मिलित्वा अन्तर्जालमाध्यमेन कस्यचन उत्कृष्टस्य ग्रन्थस्य अध्ययनं क्रियते। भाषणाभ्यासः इत्यत्र केवलं सम्भाषणस्य अभ्यासः। तस्मिन् वाट्साप् गणे उट्टङ्कनं कृत्वा किमपि न प्रेषणीयम् इति नियमः पाल्यते। इत्युक्ते तत्र केवलं ध्वनिमुद्रणानि एव प्रेषणीयानि। तृतीयम् अस्ति सुभाषितानि। अद्य तावत् वयं महाभारतम् आधारीकृत्य तत्र विद्यमानानि सुभाषितानि पठित्वा पुनश्च तस्योपरि किञ्चिदिव विश्लेषणं क्रियते। चतुर्थः अस्ति संस्कृत अध्यापकाः इति। बहुत्र विद्यालयेषु संस्कृतस्य अध्यापकाः अध्यापिकाः सन्ति। तेषां कृते अध्यापनार्थं यानि नूतनानि सौलभ्यानि उपकरणानि यदि समाजे प्रकाश्यन्ते, तेषां विषये अधिकं परिचयं प्राप्य पुनश्च यदि किमपि नूतनस्य निर्माणं करणीयं चेत् तस्मिन् विषये गभीरां चिन्तां कृत्वा तादृशानि सौलभ्यानि निर्मातव्यानि इति उद्देश्यमस्ति। किन्तु अस्मिन् विचारे तु अस्माकम् इदानीं प्रथमं सोपानम् एव। इत्थं दिव्यवाणी संस्कृतम् इति 4 प्रकल्पेषु निरताः सन्ति। संस्कृतदिनं, विश्वसंस्कृतदिनं। कदा आरभ्य विश्वसंस्कृतदिनस्य आचरणं क्रियमाणं वर्तते इत्युक्ते 1969 1900-1901 आरभ्य विश्वसंस्कृतदिनस्य आचरणं क्रियमाणं वर्तते। पुनश्च एतत् शुभदिनं प्रतिवर्षं कदा भवति इत्युक्ते श्रावणमासे पूर्णिमायां तिथ्याम् आचर्यते। तर्हि अस्मिन् वर्षे संस्कृतदिनं कदा आसीत्? अस्मिन् वर्षे अस्मिन्नेव मासे
आगस्ट् मासे 9 दिनाङ्के आसीत्। किन्तु तद्दिने बहूनि कार्यक्रमाणि भवन्ति इत्यतः अस्माभिः अद्य आचर्यते। तद्दिने बहवः महाजनाः स्ववचनानि संस्कृतेन एव प्रकाशं कृतवन्तः। अत्र पश्यामः, साक्षात् अस्माकं भारतदेशस्य प्रधानमन्त्री संस्कृतेन एक्स् इति जालस्थाने स्ववचनानि अत्र वयं द्रष्टुं शक्नुमः। अद्य श्रावणपूर्णिमादिने वयं विश्वसंस्कृतदिवसम् आचरामः। संस्कृतभाषा ज्ञानस्य अभिव्यक्तेः च अनादिस्रोतः अस्ति। तस्याः प्रभावः विविधेषु क्षेत्रेषु द्रष्टुं शक्यते। समग्रे विश्वे प्रत्येकम् अपि जनः यः संस्कृतं पठितुं तस्य प्रचारं कर्तुं च प्रयतमानः अस्ति, तस्य प्रशंसायै कश्चन अवसरः नाम एतत् दिनम्। गते दशके अस्माकं सर्वकारेण संस्कृतस्य प्रचाराय अनेके प्रयासाः कृताः सन्ति। तेषु त्रयाणां केन्द्रीय संस्कृत विश्वविद्यालयानां स्थापनं, संस्कृत अध्ययनकेन्द्राणाम् आरम्भः, संस्कृत विद्वद्भ्यः अनुदानप्रदानं, पाण्डुलिपीनां डिजिटल् माध्यमे स्थापनाय ज्ञानभारतं मिशन् इत्यादीनि सन्ति। एतेन अगणिताः छात्राः, शोधार्थिनः च लाभान्विताः जाताः इति अस्माकं प्रधानमन्त्रिणा उक्तं तस्मिन् शुभे दिने। संस्कृतम् अस्ति सर्वस्य मूलम् इति सर्वे जानन्ति एव। वेदाः वा भवतु, वेदाङ्गानि वा भवन्तु, पुराणानि, इतिहासाः, रामायणं, महाभारतं च, धर्म अर्थ काम मोक्ष शास्त्राणि, वैदिकं लौकिकं सर्वमपि संस्कृतेन एव उपनिबद्धं वर्तते। यदा वेदाः आरब्धाः तदा एव संस्कृतमपि आरब्धम् अभवत्। अतः संस्कृतम् अनादि अस्ति। संस्कृतभाषायाः कश्चन आरम्भः कालः इति वक्तुम् एव न शक्यते। अस्यां भाषायां न केवलम् आध्यात्मिकं वर्तते, किन्तु आधिभौतिकम् आधिदैविकम् अपि वर्तते। तद् गणितं वा भवतु, वातावरणस्य विषये वा भवतु, रसायनं, धनुर्वेदः, आयुर्वेदः, योगः, दर्शनानि, यत्किञ्चित् अस्ति अस्मिन् जगति तले तत् सर्वमपि संस्कृते वर्तते एव इति अस्माकं सर्वेषां दृढविश्वासः अस्ति अत्र। अतः सर्वस्य मूलं संस्कृतम् एव। तर्हि एतत् सुमधुरं संस्कृतं शिक्षणीयं चेत् के मार्गाः सन्ति इत्यस्मिन् विषये किञ्चिदिव वदामि। संस्कृतभारती इति काचित् प्रसिद्धा संस्था बेङ्गलूरुनगरे पुनश्च देहल्यां वर्तते। तेषां पत्राचारद्वारा संस्कृतम् इति कश्चन प्रकल्पः वर्तते। पाठ्यक्रमपुस्तकानि, पाठ्यपुस्तकानि च साक्षात् छात्राणां गृहे एव आयान्ति। तद्दृष्ट्वा संवत्सरे द्विवारं परीक्षा भविष्यति। अनेन मार्गेण बहवः जनाः कोविदपर्यन्तं संस्कृतं पठित्वा उत्तीर्णाः स्वे स्वे क्षेत्रेषु शोभन्ते। पुनश्च learnsanskrit.online इत्यपि विशिष्टं जालस्थानं वर्तते। एतत्तु संस्कृत प्रमोशन फाउंडेशन इत्यनया संस्थया स्थापितं वर्तते। अत्र भवन्तः द्रष्टुम् अर्हन्ति आर्ट्स, एडमिनिस्ट्रेशन, आयुर्वेदः, भगवद्गीता, बौद्धदर्शनं, गणितं, ज्योतिषं, काव्यं, वेदान्तः, योगः, वास्तुशास्त्रम् इति नैके विषयाः सन्ति। येषां सर्वेषाम् अध्ययनं सरलम् अस्ति। तदग्रे अपि दर्शयामि। मद्रास् संस्कृत कॉलेज, द मद्रास् संस्कृत कॉलेज डिजिटल कैंपस इत्यपि वर्तते विशिष्टं जालस्थानं, यत्र प्रारम्भिक पाठ्यक्रमाः पुनश्च उच्च पाठ्यक्रमाः अपि वर्तन्ते। अत्रैव भवन्तः लक्षयितुम् अर्हन्ति कति जनाः अत्र प्रविश्य शिक्षां कृतवन्तः इति। तत्र 40 अधिकाः पाठ्यक्रमाः सन्ति। पुनश्च 17 अधिकाः अध्यापकाः अपि अत्र निरताः सन्ति। इतोपि एकं वर्तते मुक्तस्वाध्यायपीठम् इति। एतत्तु केन्द्रीय संस्कृत विश्वविद्यालयेन आरब्धं वर्तते। अत्र कति जनाः लाभान्विताः? लक्षाधिकाः जनाः लाभान्विताः। पुनश्च एते छात्राः न केवलं भारतीयाः अपितु विदेशीयाः अपि। कदाचित् प्रतीतिः भवति यत्
अतीव आसक्तिरताः इति। न जाने किमर्थं, किन्तु भारतीयेषु अपि संस्कृतं प्रति प्रीतिः पुनः उज्ज्वलनीया वर्तते। sanskritfromhome.org इत्यपि अतीव प्रसिद्धं वर्तते। यत्रापि लक्षाधिकाः शिक्षार्थिनः, शताधिकाः आचार्याः, पुनश्च चतुश्शताधिकाः पाठ्यक्रमाः वर्तन्ते। अत्रापि आदेशात् आविश्वं विद्यार्थिनः प्रविश्य संस्कृतस्य अध्ययनं बहुधा कुर्वन्ति। सर्वे भवन्तु सुखिनः इत्येव अस्माकं प्रार्थना वर्तते। अस्मिन् शुभदिने, शुभ अवसरे, शुभ मुहूर्ते च कः कार्यक्रमः इति ज्ञापयितुम् अहं प्रवर्ते। प्रार्थना गीतं तु अस्माभिः श्रुतम् एव, हेमावती भगिन्या गीतं। तदनन्तरम् अहं मनोजः संस्कृतजालस्थानानि इत्यस्मिन् विषये किञ्चिदुक्तं। तदग्रे सुभाषितम् आश्रित्य कथाप्रस्तुतिः भवति। तदर्थम् अहं ज्ञानदा भगिनीम् अधुना आह्वयामि। सर्वेभ्यो नमस्काराः, धन्यवादाः च। अधुना ज्ञानदा भगिनी। नमस्कारः। अहं ज्ञानदा पुणे नगरतः महाराष्ट्रप्रान्ततः अस्मि। अहं एकां कथां वदामि। बाल्यकालात् अहं एतां कथां श्रुतवती वा पठितवती इति तु अहं न स्मरामि इदानीं, किन्तु कथां सम्यक् स्मरामि, अतः अहं कथां वदामि। कथानायकः अस्ति महाराष्ट्रदेशस्य राजा शिवाजी महाराजः इति। कथायाः द्वितीयं पात्रम् एकः अस्ति, एकः तक्षकः नाम कार्पेण्टर् इति। तर्हि वयं तस्य नामकरणं सखारामः इति कुर्मः। किमर्थम् अहम् इदानीं न स्मरामि तस्य नामधेयम्, अतः। तर्हि सर्वप्रथमं विचित्रे खलु संसारे नास्ति किञ्चित् निरर्थकम्, अश्वश्चेत् धावने वीरः भारस्य वहने खरः। एतत् सुभाषितं वयं जानीमः। अस्मिन् संसारे किञ्चित् अपि निरर्थकं न भवति। सर्वत्र प्राणिनः सन्ति, जन्तवः सन्ति, मनुष्याः अपि। कुत्रचित् कदाचित् कथञ्चित् उपयोगः भवति एव, वयं जानीमः। तर्हि एकदा किम् अभवत्? सर्वप्रथमम् अहं महाराष्ट्रदेशस्य वर्णनं करोमि। अत्र प्रतापगढः इति नामक गढः अस्ति, पर्वतः अस्ति। तत्र शिवाजी महाराजस्य एकं स्थानं वर्तते। प्रतापगढं परितः जावली नामक प्रदेशः अस्ति। इदानीमपि, अधुना अपि यदि वयं प्रतापगढं गच्छामः तर्हि पश्यामः तत्र गभीरं वनं वर्तते। प्रतापगढं परितः गभीरं वनं वर्तते। महाबलेश्वरनगरम् अस्ति न, तत्र। तर्हि वयं तत्र चिन्तनं कर्तुं शक्यते, शिवाजी महाराजस्य कालखण्डे कार्यकाले कियत् गभीरं वनं स्यात् इति। एकदा केनापि कारणेन शिवाजी महाराजः तत्र गतवान्। तत्र
एकः तक्षकः नाम कार्पेण्टर् सखारामः तं महाराजं मिलितवान्। महाराजः तस्य दिनचर्यां पृष्टवान्, किं करोति, कथं कार्यं करोति, कियत् धनं प्राप्नोति इति, किं कौशलम् अस्ति। सखारामः पादेन खञ्जः, सखारामः पादेन खञ्जः आसीत्, किन्तु सखारामस्य हस्ते प्रावीण्यम्। यदा स्वकार्यार्थं सः वृक्षकर्तनं करोति तदा एतादृशं वृक्षकर्तनं करोति स्म, वृक्षकर्तनम् अभवत् इति जनाः न ज्ञायन्ते स्म। तस्य शस्त्रम् एतादृशं चलति तर्हि वृक्षः उन्नतः एव भासते स्म। सः अधः, वृक्षः अधः न पतति इति। एतादृशं सखारामस्य कौशलं वर्तते। किन्तु यदा सखारामः महाराजं मिलितवान् तदा सखारामस्य मनसि एकः विचारः आसीत्। सखारामः उक्तवान्, भो महाराजः, अहं मम कार्ये कुशलः अस्मि, किन्तु अहं भवतः सैन्यकार्यं कर्तुम् इच्छामि, सैनिकः भवितुम् इच्छामि, शत्रोः निपातनं कर्तुम् इच्छामि इति। महाराजः चिन्तितवान्, कथं शक्यते, पादेन खञ्जः, तर्हि कथं धावनं कथं कर्तुं शक्यते। किन्तु महाराजः तदा किमपि न उक्तवान्। अग्रे यदा अफजल खान नामक विजापुरदेशीयः सरदारः तत्र आगतवान् आसीत्, तदा वयं सर्वे जानीमः महाराजः प्रतापगढस्य आश्रयं स्वीकृतवान् आसीत्। किमर्थं? प्रतापगढं परितः गभीरं वनम् आसीत्, अतः। तदा 10 वर्षानन्तरं, एषा घटना सखारामेन मेलनानन्तरं 10 वर्षाभ्यन्तरं, तर्हि तदा शिवाजी महाराजः तं सखारामम् आहूतवान्, सखारामम् उक्तवान्, भो सखाराम, त्वं सैनिकः भवितुम् इच्छसि, तर्हि आगच्छतु, मम सहायार्थं मम सैनिकः भवतु इति। सखारामस्य कृते सः कार्यं दत्तवान्। यदा अफजल खान सरदारः तथा तस्य सैनिकाः तत्र आगतवन्तः, ते श्रान्ताः अभवन्। तेषां कृते एषः प्रदेशः परिचितः नासीत्। गिर्यारोहणं, पुनः अवतरणं, पुनरारोहणं, तर्हि एतादृशः प्रदेशः तेषां कृते अपरिचितः, अतः ते बहु श्रान्ताः अभवन्। यदा यदा ते विश्रामाय वृक्षस्य आधारं स्वीकुर्वन्ति स्म, हस्तस्य आधारं स्वीकुर्वन्ति स्म, तदा तदा सः वृक्षः सैनिकानाम् उपरि, शत्रुसैनिकानाम् उपरि पतति स्म।
एतादृशं सखारामेण किं कृतं, वृक्षाणां कर्तनम् एतादृशं कृतं। वृक्षाः तत्र वृक्षकर्तनम् अभवत् इति कोऽपि सैनिकः, कोऽपि शत्रुसैनिकः न जानाति, न ज्ञातवान्। किन्तु यदा ते आधाराय वृक्षम् अवलम्बन्ते तदा तदा वृक्षस्य अधः ते मृताः। अनेन प्रकारेण शिवाजी महाराजः पादेन खञ्जस्य सखारामस्य कौशलस्य उपयोगः युक्त्या कृतवान्। अत्र अपि अहम् एकं सुभाषितं स्मरामि। अमन्त्रमक्षरं नास्ति, नास्ति मूलमनौषधम्, अयोग्यः पुरुषस्नास्ति, योजकस्तत्र दुर्लभः। कोऽपि पुरुषः अयोग्यः नास्ति, सर्वे गुणिनः एव सन्ति, सर्वे प्रवीणाः एव सन्ति, सर्वे पटवः एव सन्ति। किन्तु कस्मिन् कार्ये पटुः, कस्मिन् कार्ये निपुणः, तत्सर्वं ज्ञात्वा तं तेषु कार्येषु योजनं दुर्लभं भवति। अतः शिवाजी महाराजः अत्र योजकरूपेण कार्यं कृतवान्। नमस्कारः। कथा सम्यक् कथिता भगिनी। अतः नेतारः जानीयुः तेषां जनानां मध्ये कीदृशं कौशलं वर्तते, पुनश्च प्रत्येकं जनः कुत्र नियुक्तः भवेत् इति केवलम् उत्तमः नेता एव जानीयात्। अतः एव सः नेता, नो चेत् सः नायकस्थानम् अलङ्कर्तुं न अर्हति। धन्यवादः भगिनी, सम्यक् कथिता कथा भवत्या। तदग्रे गच्छामः, अनुसरामः। इदानीम् अस्ति हेमावती भगिन्याः अवकाशः पुनः। हेमावती भगिनी घटितघटनाम् अधुना वदति, इत्युक्ते साक्षात् तस्याः जीवने काचित् घटना घटिता अभवत्, तां घटनां स्मृत्वा अस्मान् हासयिष्यति इति अहं वक्तुं शक्नोमि। अस्तु, अधुना हेमावती भगिनी। अस्तु, वदामि। संस्कृतवाङ्मय जगति महाकवेः भारवेः नाम सर्वे जानन्ति खलु। तस्य उत्कृष्टं काव्यम् अस्ति किरातार्जुनीयम् इति। तस्मिन् काव्ये एकं नीतिवाक्यम् अस्ति, किं सहसा विदधीत न क्रियाम् अविवेकः परमापदां पदम् इति। तस्य अर्थः किं? यः कोऽपि अविचार्य त्वरया हठात् किमपि कार्यं न कुर्यात्। यदि तथा क्रियेत तर्हि किं भवति? तादृशीं व्यक्तिम् आपदः आवृण्वन्ति इत्यभिप्रायः भवतु नाम। इदानीं मया एका घटितघटना वक्तव्यं खलु। 25 वर्षेभ्यः पूर्वं मम जीवने एकदा या घटना जाता तां कथयामि। मम पुत्री 7म् 8म् वा कक्षायां पठति स्म। सा एकं पुस्तकं क्रेतुम् इच्छन्ती आसीत्। सा आवाभ्यां मातापितृभ्यां सह जयनगरे स्थितं पुस्तकापणम् आगतवती। तत्र प्रायः अर्धघण्टा यावत् अन्वेषणं कृत्वा ज्ञातवती तत् पुस्तकम् अत्र न, सरस्वती पुस्तकमन्दिरे लभ्येत इति अवदत्। मम पतिः तदा, अयि पुत्री, सम्यक् विचार्य एव आगन्तव्यं खलु इति अवदत्। किं? पुत्र्याः अवसरः सहसा विदधीत न क्रियाम्। अस्तु, पुनः सः पुत्रीं सूचितवान् यत् अत्र आपणिकात् सरस्वती पुस्तकमन्दिरस्य दूरवाणीसङ्ख्यां प्राप्नुहि। समीपे एव दूरवाणीयन्त्रं वर्तते, तत्र गत्वा एतत् पुस्तकं तत्र लभते वा इति ज्ञातुं दूरवाणीं कुरु इति।
तथैव करोमि पिता इत्युक्त्वा पुत्री सार्वजनिकदूरवाणी यन्त्रं यत्र वर्तते तस्य प्रति गन्तुम् उद्युक्ता। अहमपि ताम् अनुसृतवती। यदा सा दूरवाणीयन्त्रे नाणकं स्थापयित्वा दूरवाणीसङ्ख्यां नुदितवती तदा एव तस्य अतीव कासः आगतः। अहं तु गृहात् जलकूपीं नेतुम् एव विस्मृतवती आसम्। अतः तस्याः झटिति कासशमनं करणीयं खलु। झटिति कासशमनार्थं पोलो नामक गुलिका वर्तते, तत् क्रेतुं पार्श्वे स्थितम् आपणे पृष्टवती। आपणिका विस्मितः अभवत्। विस्मितो भूत्वा माम् अपश्यत्। अहं चिन्तितवती, एषा पोलो नामक गुलिका अपि न जानाति किम् इति चिन्तयन्ती आसम्। तया मम पुत्री मम समीपम् आगमति। सा आपणिकम् उद्देश्य क्षम्यतां महोदय, भ्रान्तिः जाता स्यात् इत्युक्तवती। नन्तरं मां किञ्चित् दूरं नीत्वा मातः पश्यतु, अस्मिन् आपणे गुलिकाः न लभन्ते, अत्र पोलो न अपोलो इत्यादि विद्युदुपकरणाः लभन्ते इति मुहुर्मुहुः हसित्वा अवदत्। द्वितीयः मम अवसरः। किं? सहसा विदधीत न क्रियाम्। अस्तु, तदनन्तरं तद्दिने सरस्वती पुस्तकमन्दिरस्य विरामदिनम् इति मम पतिः कथञ्चित् ज्ञातवान्। सः आवां प्रति आगम्य किमर्थं हसितवती इति उक्तवान्। घटितहास्यप्रसङ्गं श्रुतवान्। सः अपि हसित्वा तदनन्तरम् अवदत् यत् जयनगरे उत्तमस्य इक्षुरसस्य विक्रयणं क्रियते। इक्षुरस इत्युक्ते शुगर् केन् ज्यूस् विक्रयणं क्रियते। पुत्री, त्वं शीघ्रं गत्वा त्रयाणां चषकानाम् इक्षुरसम् आदिश। येषु एकं मम कृते शर्करेण विना सज्जीकर्तुम् आदिश इति अवदत्। अहं हसन्ती आसम्। पुत्री तु झटिति शीघ्रं गत्वा तथैव आदेशं कृतवती। इक्षुरसः उत्पादकः इदानीं विस्मितः अभवत्। शर्करस्य मूलम् इक्षुः एव। कथं वा एतत् शर्करेण विना भवितुं शक्यते इति तस्य चिन्तनं। पतिमय महोदयः तदा ज्ञातवान् तस्य दोषः। किं? सहसा विदधीत न क्रियाम् इति परिगणय आदेशं परिवर्तितवान्। किमिति? शक्तिभरिताः इक्षुरसः जम्बीररसं योजयतु इति। एवं हास्यमयम् अभवत् अस्माकं जयनगरस्य परिभ्रमणम्। अत्र भारवेः सहसा विदधीत न क्रिया। कवीनां वचः सुखं वा दुःखं वा यस्मिन् कस्मिन् अपि सन्दर्भेषु अनुकूलकरमेव भवति किल। धन्यवादाः। सम्यक् बहु सम्यक् उक्तं भगिनी त्वया। हसनं सुलभम् अस्ति, किन्तु अन्यान् हासयितुं सुलभं नास्ति तादृशं कार्यं। तथापि घटितां घटनां स्मृत्वा अस्मान् श्रावयित्वा अस्माकं मुखेषु स्मितानन्दम् आनीतवती भवति। तदर्थं पुनः धन्यवादाः। धन्यवादाः भगिनी। इदानीं गानस्य श्रवणस्य अवकाशः। तदर्थम् अत्र विशिष्टः कश्चन छात्रः उपविष्टः अस्ति, यस्य नाम कृष्णः इति। अधुना अहं कृष्णम् आह्वयामि, गानं गीत्वा अस्माकम् आनन्दं करोतु इति प्रार्थये। मम नाम साई कृष्णः। अहं पुट्टपर्ति इति पुण्यक्षेत्रे निवसामि। अधुना अहं मैत्रीं भजत इति गीतं गायामि। यदि कश्चित् वीडियो अपि ऑन करोतु कृपया।
साईराम। यदि कश्चित् दोषाः सन्ति कृपया क्षमस्व मां। साईराम। अधुना गायामि। मैत्रीं भजत अखिलहृजेत्रीं, मैत्रीं भजत अखिलहृजेत्रीम्, आत्मवदेव परानपि पश्यत, आत्मवदेव परानपि पश्यत, युद्धं त्यजत स्पर्धां त्यजत, युद्धं त्यजत स्पर्धां त्यजत, त्यजत परेष्वक्रममाक्रमणम्, त्यजत परेष्वक्रममाक्रमणम्, मैत्रीं भजत मैत्रीम्। जननी पृथिवी कामदुघास्ते, जननी पृथिवी कामदुघास्ते, जनको देवः सकलदयालु, जनको देवः सकलदयालु, दाम्यत दत्त दयध्वं जनता, दाम्यत दत्त दयध्वं जनता, श्रेयो भूयात् सकलजनानां, श्रेयो ब्रूयात् सकलजनानां, श्रेयो ब्रूयात् सकलजनानां, श्रेयो ब्रूयात् सकलजनानां, श्रेयो ब्रूयात् सकलजनानां। साईराम। धन्यवादाः महोदय, सुमधुरम् आसीत्। पुनश्च संस्कृतस्य हृदयम् एव भवान् प्रकाशितवान्। संस्कृतं तदेव वदति यत् यः सर्वभूतेषु आत्मानं पश्यति सः एव पण्डितः इति। तदेव अस्य गानस्य हृदयं सारः च आसीत्। तदर्थं पुण्यक्षेत्रात् भवान् अस्मान् सम्यक् आनन्दितवान्। पुनः पुनः वदामि धन्यवादाः। इदानीम् अग्रिमः अवसरः भवति पूर्णिमा भगिन्याः। एषा भगिनी मैसूरुनगरे निवसति। अस्मान् सुभाषितानि उक्त्वा ज्ञानबोधनं करोति अधुना। अधुना पूर्णिमा भगिनीम् आह्वयामि। नमस्ते। श्रूयते वा? आं श्रूयते भगिनी, श्रूयते, सम्यक् श्रूयते। अस्तु, सर्वेभ्यः विश्वसंस्कृतसप्ताहस्य अभिनन्दनानि। अहम् अद्य संस्कृतसुभाषितानां विषये किञ्चित् उक्त्वा कानिचन सुभाषितानि अपि वदामि। प्रथमं सुभाषितम् इत्युक्ते किं? सुष्ठु भाषितम् इति सुभाषितम्। सुभाषितानि बहु प्रभावकारी भवति। यथा रुचिः भवेत्, अर्थः भवेत्, मौल्यार्थ सर्वत्। एकसुभाषितं वदामि, तस्य माधुर्य रुचिः विषये एकसुभाषितं वदामि। द्राक्षाम्लानमुखी जाता, शर्करा चास्मतागता, सुभाषितरसस्याग्रे सुधाभीतादिवङ्गता। द्राक्षाफलं संस्कृतसुभाषितस्य माधुर्यं दृष्ट्वा, रुचिं दृष्ट्वा, द्राक्षा म्लानमुखी जाता, म्लानः अभवत् द्राक्षा। अनन्तरं शर्करं पाषाण इव अभवत्। शर्करं सर्वे इच्छन्ति खलु, तत्तु पाषाण इव अभवत्। अमृतं तु भीत्या स्वर्गं गतम्। एतत्तु रुचेः माधुर्यस्य विषयम् अभवत्। इदानीं मौल्यस्य विषये वदामः।
पृथिव्यां त्रीणि रत्नानि जलम् अन्नं सुभाषितम् मूढैः पाषाणखण्डेषु रत्नं सम्भाव्यते। किमित्युक्ते जलम् आवश्यकम्, अन्नम् आवश्यकम्। जलं विना जीवितुं न शक्यते। तथा एव सुभाषितमपि तत् स्थानं प्राप्नोति। सो मूढैः किं चिन्तयति, पाषाणखण्डेषु रत्न इति उक्त्वा तदेव स्थापयति रत्न इति। एतत्तु विषादस्य सङ्गतिः एव खलु। पाषाण रत्न तु चोरेण अपहर्तुमपि शक्यते, परन्तु सुभाषितं तथा न। इदानीं जनाः कथं कीर्तिं प्राप्नुवन्ति? केचन जनाः स्वस्य प्रयत्नेन कुर्वन्ति, केचन जनाः पितुः ऐश्वर्येण कुर्वन्ति। यथा अस्माकं राहुल गान्धी अस्ति खलु, पितामह्याः नाम्ना सः विजृम्भति। उत्तमारात्मना ख्यात्या पितृख्याताश्च मध्यमाः, मातुलेनाधमाः ख्याता श्वश्रेण अधमाधमाः। उत्तमाः आत्मना ख्याता स्वप्रयत्नेन सः उत्तमजनाः स्वप्रयत्नेन आत्मना इत्युक्ते तृतीया आत्मना ख्याता। पित्रा इत्यपि तृतीया एव खलु। पित्राख्याताश्च मध्यमः किं कुर्वन्ति? मम पिता कः जानाति वा? अंबानी अस्ति इति वदन्ति। तस्य नाम्ना सः ख्यातिं प्राप्नोति। मातुलेनाधमाः ख्याता, मम मातुः भ्राता कः जानाति वा इति। मातुलेनाधमाः ख्याता, मातुलः कः इति ख्यातः भवति। श्वशुरेण अधमाधमाः ख्यातः, श्वशुरस्य गृहं गत्वा मम श्वशुरः एतदस्ति, उन्नतस्थाने अस्ति इति यः वदति सः अधमाधमः भवति इति। तत्तु इदानीम् अवगतम्। अतः सर्वम् अपि वयं स्वप्रयत्नेन एव यत्नं कृत्वा ख्यातिं प्राप्तव्यम्। इदानीं काः अस्माकं मातृस्थानं पूरयति इति वयं पश्यामः। पृथिव्यां माताः काः इत्युक्ते राजपत्नी, गुरोः पत्नी, मित्रपत्नी तथैव च पत्नी माता स्वमाता च पञ्चैतात्मातरस्थिता। एतदुक्ते राजपत्नी, राज्ञः पत्नी सा राजमाता इति वदामः खलु, सा मित्रपत्नी, गुरोः पत्नी अपि पूर्वस्मिन् काले गुरोः पत्नी एव यदा उपनयनं कारयित्वा ते आश्रमं गच्छन्ति बालाः, ते मातृ सर्वान् पोषयन्ति सा गुरुपत्नी। तथा सा अपि मातृस्थानं प्राप्नोति। तथा पत्नी माता इत्युक्ते पत्न्याः माता इव एव खलु। तथा स्वमाता तु माता एव। स्वमाता अन्ते आगच्छति। स्वमाता किम् इत्युक्ते स्वमाता माता भवति एव, अन्येषां कृते मातृस्थानं ददातु इति अन्ते आगच्छति माता इति। एतत्तु अतः इदानीं कथं धर्माचरणं करणीयं? वयं तु धर्माचरणं करणीयं, सर्वे अपि धर्माचरणं करणीयं। कथम्? अजरामरवत् प्राज्ञः विद्यामर्थं च साधयेत् इति। गृहीतैव केशेषु मृत्युना धर्मम् आचरेत्। अर्जयतु, विद्यामर्जयतु, धनम् अर्जयतु, सर्वत्र अजरामरवत् अहं चिरञ्जीवी भवामि, तावत् पर्यन्तम् अहं पठामि अन्तः किम् अस्ति इति सर्वदा पठन्तः एव भवामः। परन्तु यदा धर्मस्य विषयः आगच्छति तथा गृहीतैव केशेषु, यदा मृत्युः केशं गृहीत्वा
कर्षयन् अस्ति इति चिन्तयित्वा वयं सर्वदा धर्मं न त्यक्तव्यं, सर्वदा वयं तदेव करणीयम्। इदानीं कथं वयं केषाञ्चन जनाः धृतराष्ट्रः वदति खलु अस्माकं मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय इति। मामकाः इति न वदामः, पाण्डवाः अपि मामकाः एव तस्य कृते, परन्तु सः वदति तदेव अत्र उक्तमस्ति। अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुदैव कुटुम्बकम् इति। सः अस्मत्पुरुषः अथवा सः अन्य इति अन्य तथा क्षुद्रपुरुषः एव तथा चिन्तयति। यः उदारमनस्कः भवति सः विश्वमेव मम कुटुम्बः इति चिन्तयति। वयमपि तथा एव भवामः। इदानीं तु किञ्चित् परोपकारस्य विषयं वदामि। आत्मार्थं जीवितं लोकेऽस्मिन् को न जीवति मानवाः, परं परोपकारार्थं यो जीवति स जीवति। आत्मानं विषये सर्वे अपि चिन्तयति, मम गृहं, मम विषयः, मम पुत्रः, तथा परोपकारार्थं यः जीवति सः एव मनुष्यः इति, सः एव जीवति इति सः वदति। तथा परोपकाराय अन्यविधाः उदाहरणमपि अस्ति। पिबन्ति नद्यः स्वयमेव नाम्भः, स्वयं न खादन्ति फलानि वृक्षाः, नादन्ति सस्यं खलु वारिवाः, परोपकारां सतां विभूतया इति। परोपकारार्थमेव सर्वेपि जीवनं करणीयम् इति। नद्यः वहन्ति, परन्तु तेषां तासां जलं ताः न पिबन्ति। स्वयं न खादन्ति फलानि वृक्षाः स्वयं तेषां फलं न खादन्ति। तथा एव सस्याः न अदन्ति सस्यम्, अदन्ति इत्युक्ते खादन्ति। सस्याः फलानि ददति, परन्तु ते तु न खादन्ति। तथा एव सर्वे अपि परोपकारिणः भवेयुः इति। अतः एकमेकं सुभाषितमपि रत्न इव वयं अस्माकं जीवने करणीयम्। अन्ते अहं विद्यायाः विषयम् एकम् उक्त्वा विरमामि। किमित्युक्ते अधिकं सर्वत्र वर्जयेत् इति। अधिकं वदामि चेत् भवती अत्र मोबैल् स्थापयित्य यत्र कुत्रापि गच्छन्ति। यतः न चोरहार्यं न च राजहार्यं न प्रादुर्भाज्यं न च भो भारकारी, ये कृते वर्धते एव नित्यं विद्याधनं सर्वधनप्रधानं। न चोरहार्यं, चोरेण कर्तुं न शक्यते, न च राजहार्यं, राजा यथा करं स्वीकरोति तथा विद्यायां कृते किमपि करं न स्वीकरोति। यथा आस्ति विभजनं करोति तथा भ्रातृवः किमपि भाजनं न करोति। तथा व्यये कृते वर्धते एव नित्यं। यदा भवान् पठन्ति, यदा कोविदा समाप्य प्रवेशा कृते पाठयति चेत् भवतः विद्या अधिकं वर्धते। यदा छात्राः शङ्कां पृच्छन्ति चेत् भवान् अधिकं पठन्ति, भवन्तः अधिकं पठन्ति। तथा एव विद्याधनं सर्वधनप्रधानं। सर्वेभ्यः शास्त्रेभ्यः सुभाषितमेव अमूल्यम् अस्ति। विद्या अमूल्यं, सुभाषितम् अमूल्यम्। अन्नं जलं विना वायु प्रथमं, वायु विना सुभाषितस्य स्थाने एव अग्रिमं भवति। वयं सर्वे अपि संस्कृतं पठामः, संस्कृतं पाठयामः, संस्कृतं सर्वत्र विस्तृत्य वयं जीवनं कुर्मः। संस्कृतमेव अस्माकं जीवनं भवेत् इति मम आशा। धन्यवादः। अवकाशार्थे धन्यवादः मनोज महोदय। भगिनी सम्यक् बोधितवती। अस्माकं गणे सर्वेषाम् अपेक्षया भवती एव ज्येष्ठा वयसा एव इति अहं चिन्तितवान्। नैव ज्ञानेन अपि भवती एव ज्येष्ठा वृद्धा च अस्माकं सर्वेषाम् अपेक्षया।
यावान् उत्साहः भवत्यां वर्तते तावान् उत्साहः बालेषु अपि न वर्तते। इदमेव विशिष्टं सर्वैः ज्ञातव्यं। धन्यवादाः। इदानीं किञ्चित् अग्रे सरामः। अधुना अश्रुतपूर्वा कथा श्राव्यते। कथायाः शीर्षकमस्ति ठठन् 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 इति। का कथा एषा? कथायाः शीर्षकं श्रुत्वा एव अहं विस्मितः अभवत्। किन्तु इदानीम् अहं क्रान्ति भगिनीम् आह्वयामि। कृपया कथां सर्वेषां कृते श्रावयतु इति प्रार्थये। नमः सर्वेभ्यः। अहं डॉक्टर क्रांति अतुल खोळगे, महाराष्ट्रतः पुणेनगरीतः अस्मि। वृत्त्या अहं वैद्या अस्मि, आयुर्वेदिक वैद्या अस्मि। एतत्तु मम प्रियकार्य अस्ति। संस्कृत अभ्यास करणीयम् एवं पाठनमपि। तर्हि अहं मनोज महोदयं प्रथमं तु धन्यवादः ददामि। मम कृते अवसरः प्राप्तः एतस्मिन् कार्यक्रमे आगत्य अहं कथां श्रावयामि। प्रथममेव अहं धन्यवादः ददामि। इदानीम् अहम् एकां कथां श्रावयामि। महाकविः कालिदासः तु सर्वे जानन्ति एव। सः बहु चतुरः कविः आसीत्। राजा भोजराजः राजा भोजराजस्य सभायां सः महोदयः आसीत्, कवि कालिदासः। एकदा राजा भोजराजः वदति, अहं कालिदासस्य कृते कविश्चक्रवर्ती इति बिरुदं ददामि इति सः सभायाम् उक्तवान्। तदा किं जातम्? अन्यकविजनानां दुःखः जातः। किमर्थं कालिदासः कविश्चक्रवर्ती एव? किमर्थम्? एता वार्ता तु नृपः जानाति एव। एतत् भवेत् एव। अग्रिमे दिने किं जातम्? अग्रिमे दिने सभायां कालिदास महोदयः अनुपस्थितः आसीत्। तदा भोजराजः उक्तवान्, अहम् एकां स्पर्धां करोमि, एकां परीक्षां करोमि। तदा सः उक्तवान्, अहम् एकं श्लोकस्य अन्तिमः भागः वदामि। सर्वे जनाः, भवन्तः सर्वे श्लोकस्य अग्रिमं भागं यत् अस्ति तत् पूर्णं करोतु। तदा सः उक्तवान्, राजा उक्तवान्, ठठन् ठठन् ठन् ठन् ठठन् ठठन् ठन् ठा। एषः भागः अस्ति, अन्तिमं भागमस्ति, श्लोकस्य अन्तिमं भागं। तर्हि तस्य पूर्वं यत् किम् अस्ति तत् पूर्णं करोतु। एकः कविः चिन्तयति, सः नद्यातीरे गच्छति, तत्र सः चिन्तयति, स्मरति, किमपि न अवगतम्। एकं तु उद्यानं गतवान्, तत्र चिन्तितवान्, किन्तु किमपि न अवगतवान्। एतत् कृत्वा अन्यकविजनानां किमपि वक्तुं न शक्नुवन्तः। तदा तस्य अग्रिमे दिने कवि कालिदास महोदयः तत्र सभायाम् आगतवान्। तदा सः एषा परीक्षा जाता एतत् ज्ञातवान्। तदा सः तत् सुभाषितम् अथवा श्लोकः पठितवान्। उक्तवान्, किमासीत् तत् श्लोकः? राज्याभिषेके मद्विहलायाः हस्ताच्युतः हेमघटस्तरुण्याः सोपानमार्गे शब्दं करोति, ठठन् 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 ठठः। कः अर्थः? सुभाषितस्य कः अर्थः? एका राजकुमारी आसीत्, तस्याः प्रियस्य राज्याभिषेकः आसीत्। राज्याभिषेकार्थं जलार्थं सः हेमघट इत्युक्ते सुवर्णघटः स्वीकृत्य नद्यातीरं गच्छति। नद्यातीरं जलं स्वीकर्तुं सः पुनः आगच्छति। किन्तु आगमनसमये तस्याः हस्तात् सः घटः पतति। तत्र सोपानमार्गमासीत्, तर्हि सोपानमार्गेषु पतन् अस्ति सः घटः। पतन् समये सः ध्वनिं करोति, ठठन् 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 ठठन्। एषः अस्ति तस्य पूर्णता, श्लोकस्य पूर्णता। धन्यवादः महोदय। सम्यक् भगिनी, बहु सम्यक्। अतः एव किल कालिदासः
सर्वेषां कवीनां गुरुः अस्ति। एव अहं स्मरामि अधुना यत् रविः अपि द्रष्टुं न शक्नोति तद् कविः अवश्यं पश्यति इति। इत्युक्ते कश्चन कविः यत् सामान्यजनाः द्रष्टुं न अर्हन्ति तद् अवश्यं कविः पश्यति। कविः राजा भोजस्य हृदयं ज्ञात्वा श्लोकस्य पूरणं सुलभतया क्षणेन कृतवान्। तादृशं सामर्थ्यं संस्कृतज्ञानामेव भवति इति वयं वक्तुम् अर्हामः। धन्यवादाः भगिनी, बहु सम्यक् कथितं भवत्या। धन्यवादः। अधुना अहं वसुमती भगिनीम् आह्वयामि। वसुमती भगिनी अपि कथां श्रावयति अधुना। काकस्य कथा इति। यदा अहं काकस्य कथा इति वदामि प्रायः सर्वेषां मनस्सु एका कथा अवश्यम् आयाति। चतुरः काकः जलं पातुं शिलाखण्डान् घटे स्थापयति इति। किन्तु अधुना वसुमती भगिनी तां कथां न वदति, अन्यां काचित् कथां वदति। अधुना वसुमती भगिनीम् आह्वयामि। अत्र आयातु भगिनी, कथां श्रावयतु। भगिनी अस्ति वा? भगिनी उपस्थिता वा? वसुमती भगिनी? आं महोदय, श्रूयते वा? श्रूयते। मुखदर्शनम् अपि भवतु, अतः वीडियो अपि ऑन करोतु इति प्रार्थये। आम्, सम्यक् दृश्यते अपि भगिनी। आरम्भः भवतु। अहं काकस्य कथां कथयामि। एषः यथा महोदयेन उक्तं, यः पाषाणखण्डान् घटे पिपासशमनाय घटे चिक्षेप सः न, किन्तु पुराणप्रसिद्धः ज्ञानी भक्तः च। तस्य नाम काकभूषुण्डी इति। काकभूषुण्डी रामायणस्य प्रमुखपात्रेषु अन्यतमः अस्ति। यस्य भगवतः रामस्य प्रति गहनभक्तिः, कालयात्राक्षमता च प्रसिद्धा अस्ति। यः प्रायः तस्य मुखः, काकस्य मुखः आसीत्, शरीरः मनुष्यशरीरः इति चित्रितः अस्ति, अतः काकभूषुण्डी इति नाम। सः चिरञ्जीविषु अमरजीविषु अन्यतमः इति मन्यते, यः कलियुगस्य आन्तपर्यन्तं जीवितः भविष्यति। काकभूषुण्डी गरुडं रामायणं कथयामास। कथानुसारं रावणयोः युद्धकाले रावणस्य पुत्रः मेघनादः श्रीरामलक्ष्मणौ च सर्पा, तथा तौ गरुत्मान् गरुडः नागात् मुमोच। सर्पेण बद्धः श्रीरामं दृष्ट्वा गरुत्मतः मनसि रामावतारं प्रति शङ्का समुद्भूता। कथं मम प्रभुः सर्पैः पीडितः भवेत्? सः तु पन्नगशयनः, कुतः तस्मै अहिभीतिः इति। ततः सः त्रिलोकसञ्चारी भागवतोत्तमं नारदं प्रपृच्छ। नारदः कर्तारं प्रजापतिं प्रष्टुम् असूचयत्। तथैव गरुत्मान् ब्रह्मदेवस्य समीपं गत्वा स्वसंशयं निवेदयत्। ब्रह्मदेवः गरुत्मतः संशयं निर्मूलयितुं कैलासाधिपतिं महादेवम् एव पटुः भवेत् इति विचिन्त्य तं महादेवं प्रति प्रेषितवान्। महादेवः गरुत्मतः संशयानां निराकरणाय तः काकभूषुण्डीं प्रति प्रेषयत्। अन्ते काकभूषुण्डी गरुत्मन्तं श्रीरामावतारस्य भूमिकां व्याख्याय तस्य संशयं दूरीकृतवान्। काकभूषुण्डेः विषये रामचरितस्य उत्तरकाण्डे एवं वर्णितमस्ति। काकभूषुण्डी श्रीरामभक्तः विद्वान् इति कथ्यते। भूषुण्डी रामायणम् इति अधुना एव लभ्यते, काव्यम् उपलभ्यते। तत् तेनैव रचितमिति कथ्यते। कस्मिंश्चित् शापस्य कारणात् मुनेः स्वप्नं
सम्पूर्णं जीवनं काकरूपेण व्ययितुं प्रवृत्तः आसीत्। परन्तु वास्तविकः काकभूषुण्डी कः, रामभक्तः काकः किमर्थम् अभवत्, रामभक्तः काकः किमर्थम् अभवत् इति अधुना जानीमः। पुराणानामनुसारं भगवान् शिवः पार्वतीं रामकथां कथयति स्म। तदा एषः काकः अपि तां कथां श्रुतवान्। स एव काकः काकभूषुण्डी इत्येव पूर्वजन्मनि पुनर्जन्मनि जातः। काकभूषुण्डी पूर्वजन्मनि शिवमुखात् श्रुतं रामकथां सम्यक् स्मरति स्म। अतः अन्येभ्यः जनेभ्यः एतां कथां व्याख्यातवान्। शिवेन कथिता कथा आध्यात्मरामायण इति ख्याता। काकभूषुण्डी कथं काकः बभूव, तस्य कथा का इति गरुत्मन्तस्य सन्देहं निर्मूलयितुं काकभूषुण्डी तस्मै निजकथां कथयां बभूव। तदनुसारं काकभूषुण्डी अयोध्यापुर्यां शूद्रगृहे अजायत। सः शिवभक्तः आसीत्, परन्तु अहङ्कारस्य प्रभावात् सः शिवं विहाय अन्यान् देवान् अवहेलनं कर्तुम् आरभे। एकदा सः उज्जयिनीं गत्वा कश्चन ब्राह्मणस्य सेवां कृत्वा जीवनं प्रारभत। सः ब्राह्मणः अपि शिवभक्तः आसीत्, परन्तु सर्वान् देवान् अद्रियते स्म। एतेन व्यग्रः काकभूषुण्डी तदा स्वगुरुम् अपमानितवान्। यदा सः अपमानितवान् तदा शिवः क्रुद्धः अभवत्। सः काकभूषुण्डीं सर्परूपं प्राप्य शतवारं जायस्व इति शशाप। परन्तु ब्राह्मणः शिवं काकभूषुण्डीं क्षन्तुं प्रार्थितवान्। अतः सः सर्परूपेण न काकरूपेण एव शतवारं जन्मं प्राप्तवान्। काकभूषुण्डी कालान्तरेण श्रीरामस्य प्रति भक्तिं श्रीरामस्य प्रति भक्तिः विकसितवती। अन्ते सः ब्राह्मण भूत्वा जातः। काकभूषुण्डी विद्याप्राप्त्यर्थं लोमशमुनेः समीपं गतः। लोमशमुनिः तस्य ज्ञानप्रवर्धनार्थम् उपदेशान् ददाति स्म। तस्मिन् अवसरे सः निर्गुणपूजायाः माहात्म्यं प्रतीतुं प्रयत्नम् आकार्षीत्। काकभूषुण्डी तेन सह विवादं करोति स्म, यतः सः शिक्षां स्वीकर्तयितुं सज्जः न आसीत्। तस्य व्यवहारेण क्रुद्धः लोमशमुनिः तं चाण्डालपक्षि इत्युक्ते काकः भव इति शशाप। सः सद्यः काकः भूत्वा इव उड्डीयत। अनन्तरं लोमशमुनिः पश्चात्तापम् अनुभूय काकं पुनः आहूतवान्। राममन्त्रोपदेशं ददौ च। तथा च सगुणब्रह्मणः सिद्धान्तान् उपदिष्टवान्। काकभूषुण्डी काकरूपेण परिवर्तयितुम् इष्टवान्, यतः सः तस्मिन्नेव रूपे सगुणब्रह्मज्ञानं प्राप्तवान्। राममन्त्रस्य प्रभावात् सः असीमभक्तः बभूव। काकभूषुण्डी इति काकभूषुण्डी अद्यापि पृथिव्यां वसति इति कथ्यते। सः रामावतारं 11 वारं साक्ष्यभूत् इति मन्यते। तथा च प्रत्येकस्मिन् त्रेतायुगे सः भगवतः रामस्य बाल्यकालं काकवत् द्रष्टुम् अयोध्यां गत्वा 5 वर्षपर्यन्तं तत्रैव तिष्ठति इति विश्वस्यते। तस्य प्रस्तावं यतोहि वाल्मीकिरामायणे न दृश्यते, तथापि आनन्दरामायणे, माधवकुण्डलीरामायणे, काकभूषुण्डीरामायणे, अध्यात्मरामायणे, योगवासिष्ठे, ब्रह्मपुराणे, स्कन्दपुराणे, विष्णुपुराणे च दृश्यते। अन्यासु स्रोतासु प्रमुखा अस्ति तमिळ् भाषायां कम्बरामायणं,
मराठीभाषायां भावार्थरामायणं, बङ्गालीभाषायां कृत्तिवासरामायणं भाषायां, तेलुगुभाषायां श्रीरङ्गनाथरामायणं, कन्नडभाषायां रामचन्द्रचरितपुराणम् इति अनेक कृतिषु काकभूषण्याः चरित्रं दृश्यते। धन्यवादः। अवकाशस्य कृते धन्यवादं समर्पयामि मनोज महोदय। धन्यवादः। नमस्कारः भगिनी। भवत्याः कथनेन वयं सर्वे रहस्यं ज्ञातवन्तः। कश्चन काकः दृश्यते चेत् सः काकः वा अथवा साक्षात् रामभक्तः वा इति को वा जानीयात्। धन्यवादाः। पुराणात् कथां स्वीकृत्य अस्मान् सम्यक् बोधितवती। इदानीम् अद्यतनस्य कार्यक्रमस्य अन्तिमः भागः वर्तते, यद् मया किञ्चिदिव वक्तव्यं, तदनन्तरं समाप्तिः भवति। तावत्पर्यन्तं कृपया प्रतीक्षां कुर्वन्तु इति सविनयं प्रार्थये। दृश्यते वा उपकरणानि इति? दृश्यते महोदय। संस्कृतस्य अध्ययनार्थं बहूनि उपकरणानि निर्मितानि सन्ति। कानिचन दूरवाणीयन्त्रे स्थापयितुं शक्यन्ते, कानिचन यूट्यूब् मध्ये सन्ति। तेषां कृते किञ्चिदिव परिचयः अधुना दीयते। तेषु अस्ति डॉक्टर नरसिंहय्य भट्ट संस्कृतम् इति काचित् यूट्यूब् प्रणाली, यूट्यूब् चैनल। अत्र भवन्तः द्रष्टुम् अर्हन्ति संस्कृतगीतानि, व्याकरणं, कोशवर्धिनी, अमरकोशाभ्यासः, ग्रन्थाध्ययनं, गीताभ्यासः, वेदाभ्यासः, कथा संस्कृतम् इति बहूनि दृश्यानि रचितानि सन्ति। अत्र संस्कृतस्य श्रवणार्थं महान् अवकाशः वर्तते। अत्र धनं देयम् इत्यपि नास्ति। केवलं यूट्यूब् मध्ये प्रविश्य एतत् सर्वमपि द्रष्टुं श्रोतुं शक्यते। अपरं दर्शयामि अष्टाध्यायी.com इति। प्रायः संस्कृताध्ययनं व्याकरणमूलमेव भवति। इत्युक्ते व्याकरणं विना संस्कृतस्य अध्ययनं न शक्यते। तदा तदा अस्माकं मनसि संशयाः भवन्ति, किं रूपम् उचितं, किं रूपम् असाधु इति। अस्मिन् जालस्थाने सर्वेषां धातूनां, सर्वेषां शब्दानां रूपाणि प्रकाशितानि वर्तन्ते। तदतिरिच्य व्याकरणग्रन्थाः, तेषां व्याख्यानानि इत्यादिकं बहु अस्ति अत्र। अत्र अपि प्रविश्य वयम् अवश्यं लाभान्विताः भवामः। अस्तु, तर्हि अहं कमपि नूतनं पदं दृष्टवान्, किन्तु तस्य को वा अर्थः? पदस्य अर्थं ज्ञातुं कोशस्य आवश्यकता वर्तते। अत्र अपि कस्यचन जनस्य महान् परिश्रमः एतत्। कोशा.sanskrit.today इति। अत्र अपि यत्किमपि पदं संस्थाप्य तस्य पदस्य अर्थं वयं ज्ञातुम् अर्हामः। अत्र 60 कोशाः एकत्र एव स्थापिताः। आङ्ग्लसंस्कृतकोशाः, कन्नडसंस्कृतकोशाः, हिन्दीसंस्कृतकोशाः, जर्मनीसंस्कृतकोशाः, पुनश्च फ्रेञ्च् संस्कृतकोशाः इति ये कोशाः अद्यपर्यन्तं प्रकाशिताः वर्तन्ते, तेषां सर्वेषां डिजिटैस् रूपेण अत्र एकस्मिन् जाले संस्थापिताः वर्तन्ते। अतः ये ज्ञानार्थिनः सन्ति तेषां कृते एतत् उपकरणं महा उपयोगी वर्तते। अपरं च अस्ति। अस्तु, अहं कोशगतम् अर्थं ज्ञातवान्, इदानीम् अहं संस्कृतसाहित्यं पठितुम् इच्छामि। तर्हि अस्मिन् जालस्थाने sanskritsaahitya.org मध्ये रघुवंशं, भगवद्गीता, रामायणं, महाभारतं, पञ्चमहाकाव्यानि, यानि उत्कृष्टानि काव्यानि संस्कृतसाहित्यवाङ्मये वर्तन्ते, तेषां सर्वेषाम् एकत्र संग्रहः नाम sanskritsaahitya.org। अत्रापि प्रविश्य आदिनं, आसप्ताहं, आमासं, नो चेत् आसंवत्सरं वयं पठन्तः रसास्वादनम्, आनन्दास्वादनं कर्तुम् अर्हामः। अपरं वर्तते गुरुकुल.com इति। एतावत् पर्यन्तं ज्येष्ठानां कृते उपकरणानि स्युः, तर्हि बालानां कृते किमपि नास्ति वा इति प्रश्नः स्यात्। अत्र पश्यन्तु मान्याः, बालानां कृते सरलकथाः, सरलसम्भाषणानि,
सचित्र महाभारत कथाः चन्दामाम कथाः नवमिश्रित गीतानि पंचतंत्रं वेदिका संस्कृत गीतानि तेनालीरामः अत्र सचित्रम् उत्तमैः चित्रैः रंगमयैः चित्रैः रचिताः कथाः अधिकाः वर्तन्ते येषां दर्शनं श्रवणम् इति उभयथा अपि शक्यते अत्र अवश्यं बालाः बालिकाः आकृष्टाः भवेयुः अन्यदपि एकं वर्तते प्रियं वद इति एतत् केवलं श्रवणार्थम् अस्माकं दूरवाणी यन्त्रे संस्थापयितुं शक्यते अत्र वैदिकग्रन्थाः शास्त्रीयग्रन्थाः दार्शनिकग्रन्थाः च ध्वनिमुद्रणरूपेण परिवर्तिताः अत्र स्थापिताः वर्तन्ते वयं श्रोतुं सरलतया वयं श्रोतुम् अर्हामः अन्तिमम् अहं दर्शयितुम् इच्छामि यत् नेटफ्लिक्स अमेज़न प्राइम इति सर्वैः श्रुतं स्यात् किन्तु किं भवन्तः जानन्ति digitalsanskrit.com इति यथा नेटफ्लिक्स प्राइम OTT इति उच्यते तद्वत् संस्कृतस्य अध्ययनार्थम् अध्यापनार्थम् अपि वर्ल्ड्स फर्स्ट ई-लर्निंग प्लेटफॉर्म इन OTT फॉर्मेट आविष्कृतं वर्तते अत्र श्रव्याणि गीतानि दृश्यानि कथाः क्रीडाः प्रहेलिकाः किं नास्ति सर्वमपि अत्र उपलभ्यते अतः एव वदामि यदि संकल्पः शुद्धः अस्ति चेत् यः कोऽपि अपायः भवतु तदर्थं कश्चन उपायः वर्तते एव यत्र अपायः तत्र उपायः पूर्वमेव निश्चितः वर्तते अतः मित्राणि मान्याः क्षणशः कणशश्चैव विद्याम् अर्थं च साधयेत् इति सुप्रसिद्धं सुभाषितं संस्कृतं प्रति आयान्तु मिलित्वा संस्कृतस्य अध्ययनं कुर्मः पुनः जयतु भारतं जयतु संस्कृतं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् जयतु भारतं जयतु संस्कृतम्